नमस्काराः। षष्ठकक्ष्यायाः रुचिरा इति पुस्तकस्य अनुशिक्षणे स्वागतम्। अद्य वयं वृक्षाः इति पञ्चमपाठस्य अभ्यासं पश्यामः। पाठं स्मरन्ति खलु? तर्हि प्रथमम् अभ्यासं पश्यामः। वचनानुसारं रिक्तस्थानानि पूरयत। अत्र शब्दानां द्वितीया विभक्तेः एकवचन, द्विवचन, बहुवचन रूपाणि आवश्यकानि। यथा वनं, वने, वनानि इति वनशब्दस्य द्वितीया विभक्ति रूपाणि सन्ति। अग्रे जले इति जलशब्दस्य द्वितीया विभक्ति द्विवचनम् अस्ति। एकवचने किं भवति? जलम्। द्विवचने जले इति दत्तम् अस्ति। बहुवचने जलानि इति भवति। जलम् इति शब्दस्य द्वितीया विभक्तौ रूपाणि कथं भवन्ति? जलं, जले, जलानि। बिम्बम् इत्यस्य रूपाणि? बिम्बम् इति एकवचने। द्विवचने किम्? बिम्बे। बहुवचने बिम्बानि। एतानि सर्वाणि नपुंसकलिङ्गपदानि सन्ति। अग्रे पश्यन्तु। पुंलिङ्गशब्दानां द्वितीया विभक्तिरूपाणि सन्ति। यथा वृक्षः इत्यस्य वृक्षं, वृक्षौ, वृक्षान्। पवन इति शब्दस्य रूपाणि कथम्? आम्। एकवचने पवनम्, द्विवचने पवनौ, बहुवचने पवनान् इति भवन्ति। पवनं, पवनौ, पवनान्। तथैव जनः इति शब्दस्य जनं, जनौ, जनान्। द्वितीयः अभ्यासः। कोष्ठकेषु प्रदत्तशब्देषु उपयुक्तविभक्तिं योजयित्वा रिक्तस्थानानि पूरयत। यथा अहं रोटिकां खादामि। रोटिका। अत्र कोष्ठके रोटिका इति आकारान्तस्त्रीलिङ्गपदम् अस्ति। तस्य द्वितीया विभक्तिरूपम् आवश्यकम्। रोटिकाम् इति द्वितीया विभक्ति एकवचनम् अस्ति। अतः अहं रोटिकां खादामि इति वाक्यम् अस्ति। क प्रश्नः अस्ति। त्वं पिबसि। आवर्णे जल इति पदमस्ति। तस्य द्वितीया विभक्तिरूपम् अस्ति जलम् इति। अतः वाक्यं भवति त्वं जलं पिबसि। ख प्रश्नः। छात्रः पश्यति। अत्र दूरदर्शन इति पदमस्ति। छात्रः किं पश्यति? आम्, छात्रः दूरदर्शनं पश्यति। ग वृक्षाः पिबन्ति। अत्र पवन इति पदम् अस्ति। वृक्षाः किं पिबन्ति? वृक्षाः पवनं पिबन्ति। घ ताः लिखन्ति। आवर्णे कथा इति पदम् अस्ति। एषः आकारान्तः स्त्रीलिङ्गशब्दः। अस्य द्वितीया विभक्ति एकवचनं किम्? कथाम्। ताः किं लिखन्ति? ताः कथां लिखन्ति। ङ आवां गच्छावः। अत्र जन्तुशाला इति पदमस्ति। आवां कुत्र गच्छावः? उत्तररूपेण द्वितीया विभक्तिपदम् आवश्यकम्। जन्तुशाला पदस्य द्वितीया विभक्तिरूपम् अस्ति जन्तुशालाम् इति। अतः वाक्यम् अस्ति आवां जन्तुशालां गच्छावः। तृतीयः अभ्यासः। अधोलिखितेषु वाक्येषु कर्तृपदानि चिनुत। क वृक्षाः नभः शिरस्सु वहन्ति। अत्र क्रियापदं किमस्ति? वहन्ति। बहुवचनरूपम् अस्ति। अधुना प्रश्नं करोमि। के वहन्ति? वृक्षाः। अत्र वृक्षाः इति कर्तृपदम् अस्ति। ख विहगाः वृक्षेषु कूजन्ति। के कूजन्ति? विहगाः। अत्र विहगाः इति कर्तृपदम् अस्ति। ग
पयोदर्पणे वृक्षाः स्वप्रतिबिम्बं पश्यन्ति। के पश्यन्ति? वृक्षाः पश्यन्ति। अत्र वृक्षाः इति कर्तृपदम् अस्ति। घ कृषकः अन्नानि उत्पादयति। अत्र क्रियापदं किमस्ति? आम्, उत्पादयति इति अस्ति। एकवचनम् अस्ति। अतः कः इति प्रश्नं करोमि। कः उत्पादयति? कृषकः उत्पादयति। अत्र कृषकः इति कर्तृपदम् अस्ति। ख सरोवरे मत्स्याः सन्ति। के सन्ति? मत्स्याः सन्ति। अत्र मत्स्याः इति कर्तृपदम् अस्ति। चतुर्थः अभ्यासः। प्रश्नानाम् उत्तराणि लिखता। क वृक्षाः कैः पातालं स्पृशन्ति? उत्तरनिमित्तं चतुर्थं पद्यखण्डं पश्यन्तु। अस्ति खलु स्पृशन्ति पादैः पातालं च इति। वृक्षाः पादैः पातालं स्पृशन्ति इति उत्तरं भवति। ख वृक्षाः किं रचयन्ति? उत्तरनिमित्तं प्रथमं पद्यखण्डं पश्यन्तु। किमस्ति? वनं वनं रचयन्ति वृक्षाः। अतः उत्तरम् अस्ति वृक्षाः वनं वनं रचयन्ति। ग विहगाः कुत्र आसीनाः? उत्तरनिमित्तं द्वितीयं पद्यखण्डं पश्यन्तु। पद्यं वदति शाखादोलासीनाः विहगाः इति। विहगाः कुत्र आसीनाः? विहगाः शाखादोलायाम् आसीनाः। घ कौतुकेन वृक्षाः किं पश्यन्ति? उत्तरनिमित्तं पञ्चमं पद्यखण्डं पश्यन्तु। किमस्ति? पयोदर्पणे स्वप्रतिबिम्बं कौतुकेन पश्यन्ति वृक्षाः। अतः उत्तरम् अस्ति कौतुकेन वृक्षाः पयोदर्पणे स्वप्रतिबिम्बं पश्यन्ति। इदानीं पञ्चमम् अभ्यासं कुर्मः। समुचितैः पदैः रिक्तस्थानानि पूरयता। अत्र अकारान्त पुंलिङ्ग शब्दानां विभक्तिरूपाणि सन्ति। आरम्भे गज शब्दस्य प्रथमा विभक्तिरूपाणि सन्ति। गजः गजौ गजाः। तर्हि अश्व शब्दस्य प्रथमा विभक्तिरूपाणि कानि? अश्वः अश्वौ अश्वाः। पश्यन्तु द्वितीया विभक्तौ सूर्य शब्दस्य रूपाणि सन्ति। सूर्यं सूर्यौ सूर्यान्। चन्द्र शब्दस्य द्वितीया विभक्ति बहुवचनम् अस्ति चन्द्रान् इति। तर्हि चन्द्र शब्दस्य द्वितीया विभक्ति रूपाणि कानि? सूर्य शब्दस्य रूपाणि पश्यतु। तथैव लिखतु चन्द्रं चन्द्रौ चन्द्रान्। तृतीया विभक्तौ किमस्ति? बिडाल शब्दः अस्ति। बिडालेन बिडालाभ्यां बिडालैः। तत्र मण्डूकाभ्याम् इति द्विवचनम् अस्ति। एषः कः शब्दः? आम्, मण्डूक इति शब्दः। एकवचनं किं भवेत्? मण्डूकेन इति एकवचनं भवति। यथा बिडालैः इति बहुवचनम् अस्ति तथा एव मण्डूकैः इति बहुवचनं भवति। पुनः पठामि। मण्डूकेन मण्डूकाभ्यां मण्डूकैः। चतुर्थी विभक्ति एकवचने सर्पाय इति शब्दः अस्ति। अस्य द्विवचनं किं भवेत्? सर्पाभ्याम् इति। बहुवचनं लिखितम् एव अस्ति सर्पेभ्यः इति। सर्पाय सर्पाभ्यां सर्पेभ्यः। तथा एव अधुना वदन्तु वानर शब्दस्य चतुर्थी विभक्ति रूपाणि कानि इति। वानराय वानराभ्यां वानरेभ्यः। अधुना पंचमी विभक्तिं पश्यामः। मोदकात् इति मोदक शब्दस्य एकवचनम् अस्ति। द्विवचनं बहुवचनं च कथम्? यथा चतुर्थी विभक्ति द्विवचनं बहुवचनं स्तः तथैव। अतः लिखन्तु मोदकात् मोदकाभ्यां मोदकेभ्यः। अत्र वृक्षेभ्यः इति पंचमी विभक्ति बहुवचनम् अस्ति। कस्य पदस्य?
आम वृक्ष इति पदस्य। एकवचनं किं भवेत्? वृक्षात्। उत्तमम्। द्विवचनं वृक्षाभ्याम्। अधुना वदन्तु वृक्षात्, वृक्षाभ्याम्, वृक्षेभ्यः। जन इति शब्दस्य षष्ठी विभक्तिः भवति जनस्य, जनयोः, जनानाम् इति। पश्यन्तु शुकानाम् इति अस्ति। एतत् कस्य शब्दस्य षष्ठी विभक्ति बहुवचनं? शुक शब्दस्य। यथा जन शब्दस्य रूपाणि तथैव शुक शब्दस्य रूपाणि लिखामः। शुकस्य, शुकयोः, शुकानाम्। अत्र सप्तमी विभक्तिः अस्ति। कस्य पदस्य? शिक्षक इति पदस्य। सप्तमी विभक्ति एकवचने शिक्षके इति लिखितम् अस्ति। द्विवचने किं भवेत्? यथा षष्ठी विभक्ति द्विवचनम् अस्ति तथैव शिक्षकयोः इति। शिक्षकेषु इति बहुवचनं लिखितम् अस्ति। शिक्षके, शिक्षकयोः, शिक्षकेषु। अग्रे मयूरयोः इति द्विवचनम् अस्ति। कः शब्दः? आम्, मयूरः इति शब्दः। मयूर शब्दस्य सप्तमी विभक्ति रूपाणि लिखामः। मयूरे, मयूरयोः, मयूरेषु। अन्तिमम् अस्ति संबोधनम् इति। एतत् आह्वानार्थम् अस्ति। यथा बालक, बालकौ, बालकाः इति। नर्तकस्य संबोधनं कथं? नर्तक इति एकवचने लिखितम् अस्ति। द्विवचने कथं? नर्तकौ इति। बहुवचने नर्तकाः इति। नर्तक, नर्तकौ, नर्तकाः। पुनः एकवारं सम्पूर्णं पठामः। प्रथमा विभक्तिः गजः, गजौ, गजाः। अश्वः, अश्वौ, अश्वाः। द्वितीया विभक्तिः सूर्यं, सूर्यौ, सूर्यान्। चन्द्रं, चन्द्रौ, चन्द्रान्। तृतीया विभक्तिः बिडालेन, बिडालाभ्यां, बिडालैः। मण्डूकेन, मण्डूकाभ्यां, मण्डूकैः। चतुर्थी विभक्तिः सर्पाय, सर्पाभ्यां, सर्पेभ्यः। वानराय, वानराभ्यां, वानरेभ्यः। पंचमी विभक्तिः मोदकात्, मोदकाभ्यां, मोदकेभ्यः। वृक्षात्, वृक्षाभ्यां, वृक्षेभ्यः। षष्ठी विभक्तिः जनस्य, जनयोः, जनानाम्। शुकस्य, शुकयोः, शुकानाम्। सप्तमी विभक्तिः शिक्षके, शिक्षकयोः, शिक्षकेषु। मयूरे, मयूरयोः, मयूरेषु। संबोधनम् बालक, बालकौ, बालकाः। नर्तक, नर्तकौ, नर्तकाः। षष्ठः अभ्यासः भिन्न प्रकृतिकं पदं चिनुत। क गंगा, लता, यमुना, नर्मदा। नद्यः काः? गंगा, यमुना, नर्मदा। तर्हि भिन्न प्रकृतिकं पदं किम्? उत्तरम् अस्ति लता। आम्, लता इति नदी नास्ति। ख उद्यानं, कुसुमं, फलं, चित्रम्। उद्यान संबद्ध विषयाः सन्ति उद्यानं, कुसुमं, फलं। तर्हि भिन्न प्रकृतिकं पदं किम्? चित्रम्। ग लेखनी, तूलिका, चटका, पाठशाला। विद्यालय संबद्ध विषयाः लेखनी, तूलिका, पाठशाला। तर्हि भिन्न प्रकृतिकं पदं किम्? चटका। एषा पक्षिजातिः अस्ति। घ आम्रं, कदलीफलं, मोदकं, नारङ्गं। फलानि कानि? आम्रं, कदलीफलं, नारङ्गम्। आम्, मोदकम् इति फलं नास्ति,
अतः भिन्नप्रकृतिकं पदम् अस्ति मोदकम्। अभ्यासः समाप्तः। अत्र वयं द्वितीया विभक्तिः अकारान्त पुंलिङ्ग शब्दानां विभक्तिरूपाणि इति विषयान् दृष्टवन्तः। अग्रिमपाठे पुनः मिलामः। धन्यवादः।